गणेशु बटुकस्तुतारतिसहाय कामान्विता स्मरारिवलविष्टरा कुसुमबाणबाणैर्युता अनङ्गकुसुमादिभिः परिवृता च सिद्धैस्त्रिभिः कदम्बवनमध्यगा त्रिपुरसुन्दरि पातु नः अनाद्यन्तो पराधीन स्वाधीन भुवनत्रयः जयत्यविरतो व्याप्तविश्वः कालो विनायकः। शास्त्रेषु एवं लिखितं द्वितीयमहाभाग उत्तमा जी समझा पता। उत्तमा तत्त्वचिन्तैव मध्यमं शास्त्रचिन्तनं निकृष्टा मन्त्रचिन्ता स्यात् तीर्थभ्रान्त्यधमाधमा। जी जी सर्वाधमा तीर्थेषु भ्रमणं जी सम ततोपि श्रेष्ठतरं भवति मन्त्रचिन्तनं, किन्तु अधमा मन्यते। यतो हि प्रपञ्चसार इत्यादिकम् उत्तमा तत्त्वचिन्ता तत्त्वचिन्तैव यथा भगवता भाष्यकारेण अद्वैतसिद्धान्तं प्रतिपादितं प्रस्थानत्रयी भाष्यादिविधौ प्रकरणग्रन्थ प्रक्रियाग्रन्थादिद्वारेण ग्राहितं तत्त्वस्य शास्त्राणां परमतात्पर्यं ग्राहितं तद्भवति सर्वोत्तमम्। जी संपत किन्तु अत्र सर्वेपि अधिकृताः न सन्ति। जी जी अत्र पदवाक्यादिविधौ कश्चित् निष्णातः स्यात्, गुरुवचांसि विश्वस्य निष्ठितः तत्र निष्ठितः अपि स्यात्। जी सब तथैव अत्र अधिकारः तत्त्वचिन्तायाम्। ये अत्र अधिकृताः तेषां कृते वैकल्पिकेन उक्तं किं नाम मध्यमं शास्त्रचिन्तनं। जी जी तत्त्वचिन्तायां येन अधिकृता साक्षात् स्वात्मा भेदेन अभ्युपगन्तुं ये अधिकृताः न सन्ति तेषां जी जी कृते चिन्तनं। जी जी तत्र उपनिषदादि तत्र त्रिकाण्डाशेषवेदस्य चिन्तनं। चिन्तनं नाम तस्य तात्पर्यनिश्चयः श्रुतिषड्लिङ्गादिविधौ तात्पर्यनिश्चयः एव तत्र भवति। मध्यमं जी निकृष्टा मन्त्रचिन्ता स्यात्, तदोपि निकृष्टा भवति मन्त्रशास्त्रेऽपि पदवाक्यप्रमाणादौ ये व्युत्पन्नाः तेषामेव व्यापारः शास्त्रस्तत्तनेपि सर्वो जनाः नाधिकारितुं शक्यते। जी जी अतैव निकृष्टं मन्त्रचिन्ता। ततोपि ये तत्र अनधिकृताः ते परमकारुणिकेन भगवता भाष्यकारेण मन्त्रचिन्तायां प्ररोचिताः। प्रपञ्चसारः मुख्यतः मन्त्रशास्त्रमेव तावद् वर्तते। तत्र मुख्ये अन्योन्यसमर्पकत्वेन मन्त्रचिन्तां कृत्वा शास्त्रचिन्तने व्युत्पन्नः भविष्यति तर्ह्येव अत्र तु ये शास्त्रचिन्तने प्रज्ञामान्द्यादि सारस्वतजनकत्वं और एतेषां ये केचन विपन्नाः उपजीव्यादिविधौ विकलाः सन्ति तेषां तत्तत् सम्पादनेन मुख्ये उत्तरोत्तरे अधिकारयितुं भगवतः अत्र प्रपञ्चसारादिग्रन्थानां निर्माणे प्रयोजनं वर्तते। निकृष्टं मन्त्रचिन्ताम् आदाय ये मन्त्रचिन्तायाम् अधिकृताः तेऽपि परम्परया शास्त्रचिन्तने अधिकृताः भविष्यन्ति। शास्त्रचिन्तने अधिकृताः जनाः तत्त्वचिन्तायां तत्त्वचिन्तायां प्ररोचिताः स्युः इति कृत्वा मन्त्रशास्त्रस्य अपि सार्थकत्वम्। उत्तरोत्तरसमर्पकत्वेनैव मन्त्राणां सार्थकत्वं तत्र उपजीव्यादि अलाभः और किं नाम सारस्वतादि प्रज्ञामान्द्यादि निवारणाय शास्त्रेषु व्युत्पादयितुं भगवता भाष्यकारस्य उपक्रमः वर्तते। तीर्थभ्रान्त्यधमाधमाः सर्वाधमा तीर्थभ्रान्ति कुरुते गङ्गासागरगमनं व्रतपरिपालनम् अथवा दानं ज्ञानविहीनः सर्वमतेन न भवति मुक्तः जन्मशतेन। गोविन्दम् इति स्तोत्रे लिखितम्। अतएव येषामपि आदरसंरम्भपूर्वकम् एव मन्त्रशास्त्राणाम् अपि अध्ययनं सप्रयोजनं वर्तते।
अर्थात तीर्थसेवनादिकम् अपेक्षया तेषाम् उत्कृष्टत्वं वर्तते। अस्य विवरणं एभ्यः पृथक् एव सङ्गृहीतं PDF मध्ये। जी भोईवट जी, जी स्वामी शरण। अस्य विवरणं परिशिष्टे दत्तं। नवमपटलस्य विवरणं नवमे पटले विवरणं वर्तते। प्रयोगक्रमदीपिका विवरणं तु तत्र सहैव टिप्पण्याम् आसीत्। प्रयोगदीपिकायाः पृथक् एव सङ्ग्रहः क्रियते। प्रयोगदीपिका पाठ्यक्रमे वर्तते। ये 50तमः पृष्ठः उद्घाट्यते। 500तमः नवम पटलस्य स्वामी शरण। प्रथमपटलस्य विवरणं तु पटलशः विवरणं भवति। यदि केवलं तत्र ग्रन्थं विनापि यदि पटलं ये किं नाम प्रयोगदीपिका अधीयते तर्हि अपि शोभनं। तत्र बहु अध्येतुं शक्यते। प्रयोगक्रमदीपिका देवतायै नमो वृत्तं बृहद्विवरणस्य तु कूर्मः प्रपञ्चसारस्य प्रयोगकर्मदीपिकाम्। शोभनं। विवरणारम्भे मङ्गलाचरणं विवरणकर्ता करोति अवर्णविग्रहम् इति देवं नामामि स्तौमि संश्रय इत्यन्वयः देवशब्देन वक्ष्यमाण सर्वमन्त्रदेवतात्मिकैका सती परदेवतो उच्यते। अवर्णविग्रहम् इति तस्य सकलरूपेण विशेषणम् अ इत्येतद्वर्णो विग्रहस्य अस्येति समासः अ इति सामान्य श्रीसीयते। आदौ यत् पठितं तत् स्मर्यते। अकारः भवति पञ्चकोणः, पञ्चावयवः अकारस्य। तत्र प्रसङ्गः आसीत्, अस्मिन् अपि आसीत्। ये किं ऋजुविमर्शिन्यां नित्याषोडशीकारणं पञ्च अवयवः पञ्चकोणात्मकः अकारः। अकारस्य पञ्चकोणाः एकस्मिन्नेव प्रविलीयन्ते, कामकलायां प्रविलीयन्ते। तो अकारः भवति अनुत्तरः। अकारः सर्ववर्णाग्र्यः। यद्वा प्रकाशस्वरूपः अकारः, अन्तिमः वर्णः हकारः विमर्शस्वरूपः। तयोः सङ्घट्टः, तयोः सामरस्यं भवति आदिहान्त यद्वा आदिक्षान्तान्तरवर्ती मातृकाः। अनेन अकारस्य एव आदिमत्वं सूच्यते। अ इति सामान्यवैखरी गृह्यते। वक्ष्यति हि वर्णजापि अकारजापो वेत्ति स्ववाच्य अभिव्यक्तसामान्यादि पूर्वान्वितस्ता अयंकारः तत्र वाचकांशस्य वर्णत्वं वाक्यांशस्य च विग्रहत्वमर्थात् भवति। वर्णविग्रहवर्जितम् इति निश्चलरूपेण विशेषणं वर्णविग्रह वेत्तारम् इति सकलनिश्चलरूपेण विशेषणं वेत्ता शास्ति। ये सर्वापि वक्ष्यमाणा मन्त्रदेवते प्रतिपत्तव्येत्यपि सूचितं। किञ्च सर्वमन्त्रदेवता सामर्थ्यात्मिकाया परदेवताया अ इत्ययं मंत्र इत्यपि सूचितं। तत्र पीठान्यासा शैवो वैष्णव्यो अन्यो वा गोमूर्ध्वकारोऽपि व्याप्ति पटलभा गिल्यङ्गानि सामान्यपटलोक्ताय विन्यास
न्यासा सर्वमन्त्रन्यासा तेह कार्याः एवं अकार प्रणव शक्ति मातृका जप अपरात्म गायत्र्यादीन गायत्र्यादीनाम् अवप्य वचोद्धव्यं तेषामपि सामान्यमन्त्ररूपतया सामान्यपटलेष्वधिमत्तन्मदत्वात् नमामि स्तौमि संस्र इति कायवाग् बुद्धिभिः परदेवतो अपश्रुतिः क्रियते यद्वा क्रियमाण विवरणं व्यापारस्य प्रपञ्चसारप्रतिपद्यायां परदेवतायां समर्पणम् एतद् आरम्भे क्रियते तत्र वाग व्यापार अर्थात वृद्धि वृत्तिः स्थाज परदेवताया गुणकर्माद्य विधान तया स्तुतिः स्यात् तथा च तदेक निष्ठो मनो व्यापारः संशयनं काव्य व्यापारस्य काय व्यापार काय व्यापारश्च तथा च तदेकनिष्ठो अकारादिवाच्यः परमेश्वरे यत् तन्निष्ठः मनोव्यापारः भवति तस्य संश्रयणं कायव्यापारः शरीरस्य व्यापारः तत् प्रवणता योगात् नतिरेव इति तत्र नम इति पदस्य व्याख्यानम् एतावता अत्र एतदपि सूचितं देवतां ध्यात्वा कर्मसमर्पणं विधाय इति यन्त्रमन्त्रदेवतानां सकलकायिकादिसमर्पणं वक्ष्यते तदपि एतेन प्रकारेण स्यात् भवनं तत्र आयिकं क्रियमाणविवरणव्यापारस्य प्रपञ्चसारप्रतिपाद्याया परदेवतायाः समर्पणम् एतदारम्भे क्रियते वाग्व्यापारः तद् तावद् विवृत्तिः वाग्व्यापारः अर्थात् अस्य अर्थस्य विवरणं भवति वाग्व्यापारः गुणकर्मादि अभिधानका स्तुतिः तथा च तदेकनिष्ठो मनोव्यापारः तदनन्तरं तत्संशयं कायव्यापारश्च तो यन्त्रमन्त्रदेवतायां सकलकायिकादिसमर्पणं यन्त्रमन्त्रदेवतायां सकलकायिकादिसमर्पणं कायिकं वाचिकं मानसं यत्किमपि व्यापारः सर्वस्य समर्पणं विधाय सकलकायिकादिसमर्पणं वक्ष्यते तद् अपि एतेन प्रकारेण स्यात् यः खलु इत्यादि इह खल्व इत्यादि इह तदनुग्रहाय ग्रन्थं चिकीर्षुरित्येवं सम्बन्धा ग्रन्थकरणम् एतद् उचितमिहत्येनेन सूचितम् इह हि देशे काले च इति अयं हि तावत् प्रसिद्धो देशः न यत्र कस्यचित् लौकिकेनोपायेन दुःखात्यन्तनिवृत्तिर्लक्ष्यते एवं काले अपि ज्ञेयम् इति लोकानुग्रह एकरत्तया कृतशरीरपरिग्रह इति ग्रन्थकरणे सामान्यहेतु उक्तः मीमांसोपनिषद सांख्ययोग कौमसूत्रादिव्याख्यानतः अधिकारार्थ लोकग्रहणं भगवानिति पूज्य स्वगुर्व अनुकरणं ग्रन्थारम्भे विद्यते क्रियते यद्वा भगवद अवतारो अयम् इति प्रसिद्धे तथा तदनुस्मरण स्मरणम् एतत् ननु परानुग्रह मात्रार्थतया शरीरपरिग्रहः सम्भव इत्याशङ्कायं तदहेतुरुच्यते सतहेतु सिद्धिसाधनलक्षणं तत्र अपरोक्षीकृत परदेवतात्म ये विवरणं विना अस्य प्रयोगकं दीपिकाया अर्थः सम्यक् न लगति अवर्णविग्रहं देवं वर्णविग्रहवर्जितं वर्णविग्रहवेत्तारं नमामि स्तौमि संशये प्रथममङ्गलाचरणे भगवतः अवर्णविग्रहं देवं वर्णविग्रहवर्जितं तत्र अवर्ण इति अकारवर्णः अवर्ण अत्र नयसमासः नास्ति यतो हि अग्रिमे भागे वर्णविग्रहवर्जितम् इति उक्तं तर्हि तत्र द्विरुक्तिः स्यात् अत एव अवर्णविग्रहं देवं वर्णविग्रहवर्जितं वर्णविग्रहवेत्तारं नमामि स्तौमि संशये अर्थात् वर्णविग्रहवर्जितम् अकारः तत्र लिखितं उपनिषत्सु अकारेण सर्वा वाक् सन्तृण्णा यथा शङ्कुना पर्णानि सन्तृण्णानि एवम् अकारेण सर्वा वाक् सन्तृण्णा अकारेण सम्पूर्णं वाङ्मयं सन्तृण्णम् अत एव तत्र येन यत् सन्तृण्णं भवति तत् तेभ्यः अतीतं भवति
अतएव प्रोक्तम् अवर्णविग्रहः। अच्छा जी, द्वितीयं भवति अस्मिन् ग्रन्थस्य प्रयोजनम् अपि अवर्णविग्रहः और द्वितीयं तृतीयं किं वर्णविग्रहवेत्तारम्। तो अवर्ण विग्रह यदि अकारादि अनचकम आहलम और वर्णादिभ्य अतीतः यदि यदि भगवान देवः परमेश्वरः, तो तत्र किं स्यात्? तत्र वर्णानां तत्र यथा उपनिषत्सु न तत्र वाक् गच्छति न मनो न विदुमनो विजानीयो यद्वा वाक् वाचः परतरत्वं परतरत्वे सति अपि तत्र वाचां वाचां साक्षित्वं वर्णविग्रहवेत्तारं वर्णविग्रहस्य वेतृत्वं यदि न स्यात् तर्हि अपि परमेश्वरस्य सर्वज्ञत्वं यद्वा अनुग्राहकत्वं न सिद्ध्यति। अत एव अवर्णविग्रहम् एकः वर्णविग्रहवर्जितं तत्र अकारादि हकारान्त कस्मिंश्चित् केनापि वर्णेन अभिव्यञ्जयितुं दुःशक्यः। वर्णविग्रहवेत्तारं वर्णस्य विग्रहं यः सम्यक् जानाति वर्णानां विग्रह तत् एकस्मिन् तन्त्रे अकारादि वर्णानाम् एकैकस्य ध्यानं वर्तते। चतुर्भुजः हस्ताभ्यां तत्तत्तायुधानि गृहीत्वा एकमुखः द्विमुखः त्रिमुखः, ये भगवत्याः शारदाम्बिकायाः एव एकैकः वर्णः एकैकः वर्णाक्षरः एवं तस्य ध्यानश्लोकाः सन्ति। शारदायाः विश्वयोनित्व प्रतिपादनम्। अच्छा, तो अस्य जातम् इह खलु इत्यादि। इह खलु लोकानुग्रहीकरसतया कृतशरीरपरिग्रहो भगवान् शङ्कराचार्यः अपरोक्षीकृतपरदेवात् देवतात्मकत्वः परमां विभूतिकाष्ठां प्राप्तः स्वयं एकता एकाकी संपदा लज्जमानो दुःखीकृतजनकरुणकारुण्यक्रान्तमानसः मानसं च सत् अनुग्रहाय समस्तागम संसार रूप संग्रह रूपं ग्रंथं कीर्षुः अभिमत सकल प्रयोजन सिद्धये प्रथमतः परदेवता तत्वानुस्मरण लक्षणम् अगजटता अद्य इत्यादिना आशीर्लक्षणं मंगलम् आचरन् ग्रंभारं औपायिकं विषयादिकम् अपि अर्थात् सूचयति अगजटतपया तप याद्यैः इत्यादिना। अस्य ग्रन्थस्य प्रयोजनं सम्बन्धविधेयप्रयोजनानि तत्र आदौ वक्तव्यानि सन्ति। अत एव लोकानुग्रहेकरसतया कृतशरीरपरिग्रहो भगवान् शङ्कराचार्यः। तत्र किं प्रोक्तं कलो शङ्करो अवतरिष्यति, भगवान् शिव एव स्वयं ये शङ्कराचार्यरूपेण अवतीर्णः। तत्र शास्त्रप्रमाणं वर्तते लोकान् शास्त्राणाम् उद्धारार्थं भगवान् शङ्कराचार्यः शिष्यैः सह शिष्यैः चतुर्णां शिष्यैः सह अवतरिष्यति। तो भगवान् शङ्कराचार्यः भवति ईशानमूर्तिः, पद्मपाद हस्तामलगत्रोटक और हस्तामलगत्रोटक विश्वरूपाचार्य पद्मपादाचार्याः भवन्ति। तत्पुरुष ईशान वामदेव सद्यो जातः। सद्यो ये चतुर्ब्रह्म पंचब्रह्म एव शिष्याणां सह पद्मपादो विश्वरूप हस्तामलगत्रोटकौ अद्वैत दीक्षा गुरवः साचार्याः पंचपान्तुमाम् इति सांप्रदायिकैः एवं स्तूयते। तो तत्र भगवान् शङ्कराचार्यः लोकानुग्रहीकरसतया कृतशरीरपरिग्रहो भगवान् शङ्कराचार्यः अपरोक्षीकृत परदेवतात्मतत्त्वः। परदेवतात्मतत्त्वं तत्त्वतः परदेवता भवति अहं विमर्श रूपिणी, अहं प्रत्यवमर्श रूपिणी भगवतीं किं अपरोक्षीकृतं भगवता अद्य शङ्कराचार्येण स्वविमर्शशक्तिरूपेण भगवती अपरोक्षीकृता। कथम् अपरोक्षीकृता? आत्मा त्वं गिरिजामतिः सहचरा। किं भवति भक्ति? शरीरं गृहं पूजा कर्तनानुष्ठानानि तदयो प्रदक्षिण विधि सूत्राणि सर्वाय आत्मा त्वम् अर्थात शिवः प्रत्यगात्मा। मतिः यया बुद्ध्या यया विमर्श शक्त्या शिवः स्वात्मा भेदेन अभ्युपगम्यते
सा भवति मतिः गिरिजामतिः सहचरा प्राणा कस्मिन् समर्पकत्वेन आयत्त यदि अवहितकरणेन्द्रियसञ्चारवतामेव भगवान् शिवः स्वात्मा भेदेन स्फुरति भगवती च तस्य शिवत्वा स्वात्मा भेदेन शिवत्व अभ्युपगमिका या विमर्शशक्तिः सा भगवती भवति। एवम् आद्यशङ्कराचार्यवर्येण तत्र भगवतः साक्षात् भगवतः शिवेन दक्षिणामूर्तिना यदानीं शिवत्वे शङ्कराचार्यरूपेण यदानीम् अवतीर्णः तदानीं भगवती किं कृता अपरोक्षीकृता परदेवतात्मतत्त्वः परमां विभूतिकाष्ठां प्राप्तः। तो भगवत्याः परतरं किमपि नास्ति। अत एव परमां विभूतिकाष्ठां प्राप्तः स्वयमेकाकी सम्पदा लज्जमानो तत्र एकः यन्मयादिगतं तत्र भगवतः यद्यपि शङ्करावतारः सर्वज्ञः जानाति यदि अधिकारपरिपाकतारतम्येनैव सर्वेषां तत्तत् तत्तत् निष्ठायाम् अधिकारः भवति तथापि अहं स्वात्मनिष्ठः मया तु प्रत्यगतत्वमधिगतं किन्तु जनाः पराङ्मुखाः स्वात्मानं अजानानः जनाः अविद्याकामकर्मभिः प्रेयमानाः गुरुतरं दुःखम् अनुभवन्ति इति ते लोकान् जिगृक्षया प्रेरिता तु लज्जमानाः यदि स्वयं सर्वो जनाः परितः बुभुक्षिताः क्षुधार्तिताः सन्ति एक एव स्वादुभुञ्जानः स किं साधु मन्यते तो तत्र स लज्जास्पदः तत्र यावत् अन्येषामपि दुःखम् अविद्याजन्यं दुःखम् अहं न निवारयिष्ये तावत् स्वयं जीवन्मुक्तिः सुखं मत्कृते तत् मम सन्तोषाय न भविष्यति इति कृत्वा भगवता शङ्कराचार्येण समस्तागमसारसङ्ग्रहरूपं ग्रन्थं चिकीर्षुः। तो आगमशास्त्रे समेषाम् अधिकारः विद्यते वेदेषु केषाञ्चिदेव कुलीनानां ये गर्भवासादि पुंसवनादिम् आरभ्य वेदारम्भ सावित्रजन्मपर्यन्तं ये सन्ति ये कुलपरम्परातः येषां वेदी और वेदश्च अक्षुण्णं वर्तते न भ्रष्टाः तेषां भवति वैदिकेषु अधिकारः अन्येषां स्मार्तेषु अधिकारः अन्येषां पुराण इतिहासेषु अधिकारः पुराण इतिहास इत्यादीनाम् अध्ययनपूर्वकम् अपि परमं प्राप्तुं शक्यते ये तत्रापि अनधिकृताः अर्थात् केनचित् प्रतिबन्धेन ये श्रौतं स्मार्तं पौराणिकं च वर्तमानम् अनुसर्तुं न शक्नुवन्ति तेषां कृते भगवतः प्रायश्चित्ते भयमनवानः ब्राह्मणस्तन्त्रमाश्रयेत् तन्त्रशास्त्रं निरमायि आशीललक्षणं च मङ्गलाचरणं तत्र अस्मिन् मङ्गलाचरण एव किं भवति ग्रन्थारम्भप्रयोजनम् अपि वर्तते मङ्गलाचरण एव प्रयोजनम् उपनिबद्धं जे भवता किमपि पृच्छ्यते नीरज भरद्वाज जी मयि अकस्मात् तेभ्यः हस्तम् उत्थापितम् तर्हि हस्तोत्थापनं तर्हि एव करणीयम् इदानीं किमपि पृष्टव्यं स्यात् नो चेत् पाठे व्यवधानं भवति इह खल्वपि इह तदनुग्रहाय ग्रन्थं चिकीर्षुदित्येवं सम्बन्धः ग्रन्थकरणमेतद् उचितम् इह इत्यनेन सूचितम् इह हि देशे काले च इह नाम अस्मिन् देशे तावत् प्रसिद्धो देशः न ह्यत्र कस्यचित् लौकिकेन उपायेन निवृत्तिः शक्यते लक्ष्यते एवं कालेऽपि ज्ञेयम् दुःखे वेगेन स आगमिकेन किं भास्कररायेण लिखितम् केदाराद् उदीचि सन्ति विद्वत्समाजाः तत्र भङ्ग्या समुद्रात् गौडदेशान्तराले हिमवत् पर्वतम् आरभ्य
समुद्र सेतुः सेतुः अर्थात रामेश्वर पर्यन्तं यत् आर्यावर्त देशः ब्रह्मावर्तः वर्तते तत्रत्यानाम् एव आगमेषु अधिकारः बहिर्स्थितानाम् आगमे अधिकारः नास्ति तावत् प्रसिद्धो देशः देशानुसार आचार्यः देशकालवित् स्यात् आगमशास्त्रे अस्मिन् देशे समुत्पन्नानाम् अधिकारः अत्युत्तमपक्षे तु ब्राह्मणस्तन्त्रमाश्रयेत् इति कृत्वा ब्राह्मणानां यत् ब्राह्मणः निष्कारणः निष्कारणो षडङ्गो वेदो अध्ययो ज्ञेयश्च इत्यादिरीत्या ये ब्राह्मणाः तत्र निर्वोढुं न शक्नुवन्ति तेषां कृते आगमशास्त्रं प्रणीतं देशं कालेऽपि कलौ तु कलौ किं भवति कलौ आगमशास्त्रम् एव प्रशस्यते लोकानुग्रहे कृतयुगे वेदाः द्वापरे त्रेतायां स्मृतयः द्वापरे पुराणेतिहासः कलौ आगमशास्त्रम् आगमशास्त्रं कालानुसारेण देशानुसारेण अपि भगवता भाष्यकारेण शङ्करभगवत्पाद्येन जनानां दुःखनिवृत्तिः आत्यन्तिकी दुःखनिवृत्तिः केवलम् आगमशास्त्रपरिशीलनेनैव भवितुं शक्नोति इति कृत्वा लोकानुग्रहेकरसतया कृतशरीरपरिग्रहः इति ग्रन्थकरणे सामान्य हेतुरुक्तः ग्रन्थारम्भहेतुः किं भवति ग्रन्थारम्भहेतुः अत्र ग्रन्थारम्भहेतुः उक्तः मीमांसोपनिषत् सांख्य योग काम सूत्रादि व्याख्यानतः तदधिकार्यानुग्रहो अनुग्रह अनुग्रह योगात् लोकग्रहणम् लोकानुग्रह लोक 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 लोकसंग्रह किम् तत्र लोकसंग्रह यथा आर्तानां रुग्णः वैद्यप्रभृतयः वैद्यादिकाः ते औषधिदानेन यद्वा अन्येपि केचन धनवित्तादिदानेन इष्टतत्त्वपूर्तादिविधो जनानां क्षुत्रट इत्यादि बाधां बाधायाः निराकरणं कुर्वन्ति किन्तु अत्र भगवता भाष्यकारस्य परमं प्रयोजनं तत्र लोकानुग्ररहेतुः लोकसंग्रहः कथं कृतम् इति वदति प्रयोगदीपिकाकारः मीमांसोपनिषत्साङ्ख्ययोगकामसूत्रादिव्याख्यानतः सर्वेषाम् आदि इत्यनेन सर्वेषाम् 18 विद्यास्थानानां ग्रहणं भवति किन्तु 18 स्थानेषु यतोहि भगवतः भाष्यकारस्य व्याख्या स्वतन्त्रा व्याख्या नोपलभ्यते अत एव प्रस्थानतरी भाष्यं तस्मिन् समर्पकत्वेन यत्किमपि गुरुक्रमपरम्परातः यत्किमपि आगच्छति तत्र अन्येभ्यः अनधिकृतेभ्यः गोपनीयत्वात् अन्यत् रहस्यस्य भगवतः गुरुशिष्यपरम्परातः द्विधा भवति भगवता भाष्यकाराणां परम्परा एकास्तु वैदिकी परम्परा प्रस्थानत्रय भाष्यं तत् अतीव निर्वण्णानां कृते प्रणिहित वृहद एषणात्रयवतां कृते अधिकारिणां कृते भवति वैदिकी परम्परा अर्थात वेदार्थ वेदस्य महातात्पर्य निश्चयात् ऊर्ध्वं या परम्परा प्राप्यते सा परम्परा निर्विण्णानां कृते भवति अन्ये ये ऐहिकम् आमुष्मिकं च इच्छन्ति तेषां कृते ये पंच एते 9 गृहस्थशिष्यादिद्वारेण एतेषां स्वमन्तव्यम् अर्थात स्वमतं प्रवर्तितं भगवता भाष्यकारे तो भगवान् इति पूजया स्वगुरुनुस्मरणं ग्रन्थारम्भे क्रियते तत्र भगवान् भगवदवतारोऽयम् इति प्रसिद्धेः तदनुस्मरणीय स्मरणम् एतत् शङ्करं शङ्कराचार्यं केशवं बादरायणं सूत्रभाष्यकृतौ वन्दे भगवन्तौ पुनः पुनः अन्योन्य समर्पकत्वं वर्तते असति भगवतः भाष्यकारे वेदानां यथार्थ तात्पर्य निश्चायकत्वे असति वेदानां कोऽपि स्वमनः कोऽपि यथार्थं वेदानां प्रवर्तयितुं न शक्ष्यते असति मूले असति वेदस्य वेदराशौ वेदराशेः असति
तत्र किमपि कस्योपरि भाष्यं स्यात् इति दुरवस्था स्यात्। एवम् उभयोः शिवकेशवयोः अत्र अविनाभावः। तत्र शिवः भवति भगवान् आद्यशङ्कराचार्यः, केशवः भवति भगवान् सूत्रकारः। अत एव भगवदवतारोऽयम् इति प्रसिद्धेः, तथा तदनुस्मरणम् एतत् अकारः। ननु इह यत् प्रोक्तं तस्य ग्रन्थप्रयोजननिरूपणे भवति ग्रन्थस्य प्रयोजनम् एतावता स्थापितम्। इदानीं शारदायाः विश्वयोनित्वम्। विश्वयोनित्वं शारदायाः तस्य योनिं परिपश्यन्ति धीराः तस्मिन् हतस्थुर्भुवनानि विश्वा। तत्र योनि इति उक्ते सति कारणनिर्देशः। विश्वयोनित्वं शास्त्रयोनित्वात्। शास्त्रात्मिका भगवती शारदा भवति, अतएव शारदाम्बिकायाः एव विश्वयोनित्वं। विश्वं किं नाम विश्वं कीदृशं तत्सर्वं शास्त्रमुखेनैव ज्ञातुं शक्यते। शास्त्राणां शास्त्रार्थस्य च अधिष्ठात्री भगवती शारदाम्बिका वर्तते। सा यत एव सा भगवती शारदाम्बा एव विश्वयोनिः इति पदेन निर्दिष्टा। ननु पराग्रह अनुग्रह मात्रार्थतया शरीर परिग्रह संभव इत्याशंकायां तद्हेतुरुच्यते। तो ये परानुग्रह मार्थतया एव शरीर ग्रहणं महत्कष्टं भवति। यदि भगवता शंकराचार्येण अपि तथैव किं ये मात्रमूदकवत्येव सर्वं न प्राप्तं। तत्सर्वं सुलभं नैव आसीत्। महदा कष्टेन विद्यार्जनं कृतं, गुरुपसदनं कृतं, गुरूणां शुश्रूषा इत्यादि विधौ सर्वाणि शास्त्राणि शास्त्रार्थं च शास्त्रस्य महातात्पर्यं च अधिगतं। तदनन्तरं ते संग्रहे प्रवृत्ताः अभवन्। परानुग्रहमात्रतया एव शरीरपरिग्रहः सम्भवः तन्न सम्भवति। यतो हि भगवान् शिवः सर्वव्यापकः सर्वाधिष्ठानः सर्वं स एव सर्वाणि तत्र घटपटादिरूपान् विभर्ति। शिवबहिर्भूतं किमपि नास्ति। तो स्वयं सुमहिम्न्यवस्थितः शिवः संकल्पेनैव सम्पूर्णता। येन संकल्पेन शिवेन सृष्टिः निर्मिता, तेनैव जनानां दुःखादीन् कथं न निवारयति। तो शरीरपरिग्रहः किमर्थं कृतम्, अवतारहेतुः अत्र स्पष्टम् इत्याशङ्कायां तत् हेतुरुच्यते। स च हेतुः साधनलक्षणम्। सिद्धित सिद्धि तत् साधनलक्षणम्। तत्र हेतुः सिद्धि तत् साधनलक्षणम्। तत्र हेतुः सिद्धि तत् साधनलक्षणम्। तत्र सिद्धिः और सिद्धेः साधनम् अपि वर्तते। तत्र अपरोक्षीकृत परदेवतात्मतत्त्व इति स्वसाधनलक्षणो हेतुः। परदेवतेन साधकात्मनस्तत्त्वं साधकात्मनः तत्त्वं। परदेवता तत्र अपरोक्षीकृत परदेवतात्मतत्त्वं स्वसाधनलक्षणः। स्पष्टं भवति न वा? परानुग्रह मात्रार्थतया शरीर परिग्रह संभवः न भवति, तो तस्य हेतुः परानुग्रह परानुग्रह मात्रार्थता व्यतिरिक्तं कश्चित् हेतुः वक्तव्यम्। तो तत्र हेतुः दीयते सिद्धि तत् साधनलक्षणम्। तत्र सिद्धि किम् अपरोक्षित परमदेवता आत्मतत्त्व इति स्वसाधनलक्षणो हेतुः। परदेवतैव साधकात्मनः तत्त्वम्। स्वात्माभेदेन परदेवतायाः भगवत्याः वक्ष्यमाण शारदाम्बिकायाः स्वात्माभेदेन अभ्युपगमः अत्र हेतुः। परदेवता एव साधकात्मन तत्त्वम्। साधकस्य सिद्धि तत् साधनलक्षणं। सिद्धेः साधकं किं सिद्धिर्भवति परानुग्रह, तस्य साधनं स्वात्माभेदेन परदेवतायाः। अन्यत्र तत्र शास्त्रे लिखितम् आदिमान्त्यविहीनास्ते मंत्रा स्युः शरदब्रवत्। यदि अकारम् आरभ्य और मकार पर्यन्तम् अहमर्धः अविज्ञाय मंत्रे प्रवर्त्यते, मंत्रेषु कश्चित् प्रवर्तेत, ते सर्वे मंत्रा विफला भवन्ति। अन्यत्र तु करणानीव देहिनः वर्तन्ते स्वस्वव्यापारे करणानीव देहिनः। सर्वे मंत्राः
यथा जनाः स्वेच्छया करपादादिसञ्चारेण यत्किमपि तेभ्यः वचनादानगमनविसर्ग आनन्द इत्यादिषु प्रवृत्ताः भवति, तद्वत् सर्वेपि मन्त्राः मन्त्रसिद्धस्य अर्थात् अहमर्थस्य ज्ञातुः सर्वेपि मन्त्राः एवमेव स्वस्वव्यापारे नियोजयितुं योग्याः भवन्ति। परदेवता एव साधनस्तत्त्वं मंत्रन्यास जप योगादिभिश्च तदपरोक्षीकरणम् इति सिद्धिः तस्य साधनं स्पष्टं जातम्। क्यों जी भोवी भट्ट जी? ये पावे सर। अच्छा, परदेवता एव साधकात्मनस्तत्त्वम् और तत्र मन मंत्र न्यास जप योगादिभिश्च तद अपरोक्षीकरणम्। तो अपरोक्षः कथं स्यात्? परदेवता, अत्र परदेवताया अपरोक्षत्वे यथा अत्र शारदा भवति वर्णात्मिका मातृकाक्षरात्मिका, मंत्राणां मातृका देवी, ज्ञानानां ज्ञानरूपिणी, मंत्राणां मातृका देवी, ज्ञानानां ज्ञानरूपिणी, शून्यानां चिन्मयातीता, ज्ञानानां चिन्मयातीता, शून्यानां शून्यसाक्षी। एवं वर्णात्मिकाया भगवती वर्तते। वर्णेभ्यः एतावता यदस्माभिः उच्चार्यते, बहुधादिभिः श्रूयते, यत्किमपि लिख्यते, यत्किमपि पठ्यते तत्सर्वं वर्णात्मकं भवति। मन्त्राक्षर वर्णाक्षरं विना कोऽपि किमपि अभिधातुम् अभिव्यञ्जयितुं कोऽपि किमपि अधिगन्तुं न शक्नोति। किन्तु अत्र रहस्यं, ये अज्ञातार्थे अस्मिन् कन् प्रत्ययः भवति, किन् प्रत्ययः वा द्विविधि मातृका इत्यस्मिन् कन् प्रत्यय किन् वा, अज्ञातार्थे कन् प्रत्यय, अज्ञातार्थे कन् कन् प्रत्यय। तो स्वयं मातृकाः अज्ञाता भवन्ति, मातृकाः स्वयं अज्ञाता भवन्ति, किन्तु मातृकाभिः सर्वं ज्ञाप्यते। अतः एव यः गुरुणा सकाशात् मातृकानां रहस्यं मातृकारूपिणीं भगवतीं शारदाम्बाम् अपरोक्षी अर्थात् स्वात्मा भेदेन अभ्युपगति अहमर्थ यद्वा प्रत्यवमर्शरूपिणीं भगवतीं शारदाम्बिकां जानाति तस्यैव भवति अपरोक्षीकरणम्। तत्र अपरोक्षीकरणं शक्तिपातादिभिरपि भवति, अकिञ्चित् चिन्तकस्यैव गुरुणा प्रतिबोधितः इत्यादिविधौ। और द्वितीयं भवति आणवोपायः। आणवोपायम् आसाद्य मन्त्रपूर्वकं न्यासपूर्वकं जप योगादिभिः योगेन अदृष्टेन अपि सर्वत्र मातृकार्थः स्फुटं भवति। मातृकाक्षराणामपि तत्र अहमर्थे समर्पकत्वेन प्रत्यभिज्ञानं भवति। परमां विभूतिकाष्ठां प्राप्त इति सिद्धिलक्षणो हेतुः। परदैवल्य सिद्धिपर्यन्तां विभूतिम् इति भावः। तत्र आत्मनः सिद्धिम् आत्मनः पूर्णतां प्राप्य एव भगवान् शङ्करः न सन्तुष्टः। भगवान् शङ्करः नाम शिव एव भगवान् शङ्कराचार्यरूपेण अवतीर्णः स्वयं स्व प्रत्यववर्षरूपिणीं शारदाम्बिकां स्वात्मा भेदेन अभ्युपगम्य। तत्र मङ्गलाचरणे उक्तम् एकस्मिन् ये शारीरकमीमांसायां वक्तारमासाद्य यमैव नित्या सरस्वती स्वार्थ समन्विताक्षी निरस्त दुस्तर्ग कलंक पंका नमामि तं शंकरमर्चिता। शङ्करमर्जिताङ्घ्रिं स शङ्करः शङ्करभगवत्पूज्यपादाः सरस्वती स्वार्थ समन्विता भूत इत्यस्य को अर्थः? सरस्वती अन्यथा परार्थ समन्विता भवति। मातृकाक्षरा वर्णात्मिका सरस्वती अन्यं मन्यं ज्ञापयति। अन्योन्यस्य घटपटादीनां ज्ञापकत्वं भवति मातृकाक्षराणां सरस्वत्याः। किन्तु यदि वक्तारं भगवन्तं शङ्करभगवत्पादम् आसाद्य सा एव सरस्वती आदिख्यान्त आदि मान्तवर्णात्मिका तं वक्तारम् आसाद्य स्वार्थसमन्विता अभूत्। स्वार्थता तस्मिन् अहमर्थस्य ज्ञापिका जाता। अन्यत्र तु वाचां क्वचिदस्याः परमं जगाम। तत्र
इदङ्कारास्पदत्वमेव तावत् इदङ्कारास्पदमेव वचोभिः निरूपयितुं शक्यते। किन्तु यं वक्तारं साक्षात् शिव शङ्करं शृङ्गधोपूयपादेन अवतीर्णं शिवं वक्तारम् आसाद्य सरस्वती स्वार्थसमन्विता अभूत्। अन्यान् आसाद्य तु स्वात्मव्यतिरिक्तान् एव अर्थान् व्यावायति किं भ्रमयति भारतीत उर्वृत्तिभिरुक्तजना उक्तजडान् भारती तत्र भ्रमयति, सर्वान् अन्यान् भ्रामयति, किन्तु स्वतः स्वात्मनिष्ठः भगवान् शङ्करः आत्मनः वाङ्मनोभियतीतं स्वात्मानं प्रत्यभिजानाति आत्मना शिवत्वं स्वात्मा भेदेन अभ्युपगतवान् यद्वा स्वयं शिव एव तत्र यहापि एवं ब्रह्म सन् ब्रह्माप्येति शिव सन् शिवम् आप्येति इति न्यायः लगति। तो स एव भक्तम् एव वक्तारम् आसाद्य सरस्वती स्वार्थ अहमर्थ समन्विता भूत्। तो यावत् अहमर्थः न भवति तावत् उच्यते शास्त्रे तेन भवतेन किं वाक्यं प्रश्नेऽस्मिन् को भवान् इति। ये भौतिकादयः ये नित्यभेदं प्रतिपादयितारः सन्ति तेभ्यः अहमर्थविषये किमपि वक्तुं न शक्यते। तो तेषां तान् आसाद्य सरस्वती परार्थसमन्विता आसीत्। अत्र सरस्वती स्वार्थसमन्विता। तो स्वार्थसमन्विता सती सा भगवान् भाष्यकारः भगवान् शङ्करभगवत्पादः अन्येषाम् उपकाराय आत्मानम् अविजानानो इमे जनाः सर्वे तत्र तावत् अन्धकारे निमग्नाः अविद्या कामकर्म वर्तमानम् अनुसरन्ति दुःखं च निपतन्ति दुःखं च प्राप्नुवन्ति अतएव अनुग्रह अत्र तदनुग्रहाय इति यत् प्रयोजनं दर्शयिष्यते तत्प्रकारोऽपि दर्शितः। तो तेषाम् अनुग्रहाय भगवान् शङ्करः अवतीर्णः शङ्करभगवत्पादरूपेण चतुर्णां स शिष्याणां शङ्करो अवतिष्यति। ईशानवामदेव सद्योजात अघोर इति रूपेण भगवान् शिव एव अवतीर्णः। तो तावता कार्यं न चलति। अवतीर्य भगवान् शङ्करभगवत्पादः अनुग्राह्यान् कथम् अनुग्रह कथं करोति इति तत्र अस्मिन् ग्रन्थे मीमांस्यते। अथ एतद् हेतुक एव ग्रन्थकरणे विशेषहेतुरुच्यते। स्वयम् एकाकी सम्पदलज्यमानो एकाकी सम्पदा कश्चिदाढ्यः कदर्यश्च सन् स स्वयं आढ्यः अन्यान् परितः विपन्नान् वीक्ष्य किमपि कागिणिकामपि यदि स्वप्रसेवकात् न निस्सारयति तेषां कृते स तु महत् गर्हितः मन्यते। एवमेव ज्ञानेऽपि एवमेव भवति। स्वयं ज्ञानी स्वयं तापत्रेभ्यः विनिर्मुक्तः सन् जनान् दुःखान् वीक्ष्य यः न विद्राव्यते यः न विद्रुतः स तु गर्हितः। अतएव दुःखजनकारुण्यक्रान्तमानसं च सन् परमां विभूतिकाष्ठां प्राप्तो अपर इह असुलभ इत्यसौ स्वसिद्धिरेव एकाकी सम्पद भवति तथा स्वयं लज्जमानः। तथां ह्येष स्वभाव इति भावः। तत्र उत्तम पुरुषाणां कृते येषां स्वभाव एव भवति ये स्वयं इमे सुखिनः सन्तः अन्येषां दुःखं निवार्य तान् अपि तेषामपि सुखम् इच्छन्ति। चकारः प्रावृत्तहेतोरपि समुच्चयार्थः। तदनुग्रहाय इति दुःखितजनानाम् अनुग्रहसिद्धया नानासिद्धिप्रक्रमा परमकैवल्यपर्यन्ता कृत्स्ना विभूतिः प्राप्तिश्च अयम् अनुग्रहः। नानासिद्धिप्रक्रमः तत्तत् मन्त्रगणं भगवत्या मानसार्चने वर्तते। नानामन्त्रगणं तदर्थमखिलं तत्साधनं तत्फलं व्याचक्षाणमदग्रकान्तिकलये यत्किञ्चित् आद्यं महा भगवती प्रकाशरूपा मणिद्वीपस्य द्वारे स्थिता नाना यथा तत्र एतेषाम् एक कृष्णिगर्भब्रह्माण्ड यस्मिन् अस्माकं सप्तलोकी सप्त चतुर्दश भुवनानि सन्ति।
तस्य ब्रह्मा तत्र गतः। मणिद्वीपे देवी भागवते कथा आयाति। तो तत्र असंख्याता अर्बुद खर्बुद संख्याकाः ब्रह्मांड कदम्बा उदायमानाः सन्ति कारणार्णवे। तेभ्यः अतीतं भवति भगवत्याः मणिद्वीपं। तत्र मणिद्वीपे एका कञ्चुकी भवति, तिरस्करिणी भगवति। तो इदानीं ब्रह्मा तत्र गच्छति भगवत्याः दर्शनार्थं, तया निवार्यते, भवती न जानाति किम्, अहं ब्रह्मा सृष्टिकर्ता। तया पृच्छ्यते कञ्जुगी तत्र देव्याः तिरस्करिण्याः, अत्र तु अर्बुदशः ब्रह्मा सन्ति, भवान् कस्य ब्रह्माण्डस्य ब्रह्मा? अहं कृष्णगर्भब्रह्माण्डस्य ब्रह्मा अस्मि, माम् अनुज्ञायतां। तत्र इदानीं समयः नास्ति, किञ्चित् कालं यावत् प्रतीक्ष। तत्र देवानां तत्र गतिः नास्ति। नानासिद्धि परमकैवल्यपर्यन्ताः एकसमये भवनिस्पृहाय परमानन्दस्वरूपां गतिं। तो तत्र भगवती सर्वेषां तत्तत् कामनानुसारेण सर्वेषां मनोरथान् पूरयति मणिद्वीपे। तो अत्र तु भवती परमकैवल्यपर्यन्तां नानासिद्धिप्रये सिद्धि जालं इच्छन्ति, ये केवलम् ऐहिकीम् आमुष्मिकीं वा सिद्धिम् इच्छन्ति, तेषां कृते तत्तत् मंत्र उपायादिकम् उपदिशति। अत्र परमकैवल्यपर्यन्ताम् एकसमये भवनिस्पृहाय परमानन्दस्वरूपां गतिम्। एवं कृत्स्ना विभूतिः तत्प्राप्ति च अयम् अनुग्रहः। अन्यत्र तु द्रावणो अनुग्रहः। अनुग्रहः नाम तत्र विवेकवैराग्यादीन् सम्पाद्य शिष्यस्य उत्पाद्य। तत्र वेदान्तेषु इव आगमशास्त्रे विवेकवैराग्यपूर्वकं गुरुपसदनं न भवति, किन्तु आगमशास्त्रे उपसन्नः शिशुः शिष्यः शिष्यस्य पासच्छेदनशक्तिपातादिविधौ तस्मिन् शमदमादिषट्सम्पत्तिः यद्वा विवेकवैराग्यादीनां स्वतः एव उदयः भवति। तो अतएव अत्र भगवतः अनुग्राहिकी शक्तिः एव अत्र प्रधाना। अनेन अस्यापि उक्तानुग्रह साधने पर्याप्तता साधिता, किंच परोक्षाणां भूयसाम् अर्थानाम् असद्भावोपोह सूचितः। सद्भावस्य अर्थात् केवलं आमुष्मिकम् एव नहि, किन्तु ऐहिकम् अपि। तो अत्र ऐहिकम् अपि तस्मिन् मुख्ये समर्पकत्वेन भवति। तैत्तिरीय उपनिषद भाष्ये प्रज्ञामान्द्यं ततो मीष्यमावह लोमशां भजवित्सस्वाहा यद्वा अन्नपाने च सर्वदा इत्यादिषु यद्वा समेन्द्रो मेधया स्पृणोत मृतस्य देवधारणो भूयासम् इत्यादि वचोभिः यदि प्रज्ञामान्द्येन शास्त्रार्थः निश्चेतुं न शक्यते। यदि धनजनादिविध वैकल्येन जीवनमुक्तिसुखे बाधा आयाति, तर्हि आदौ येषां सम्पादनम् अपि ब्रह्मविद्यात्मिकायाः भगवत्याः आराधनेन कुर्युः। तस्य अन्नधनादीनां कृते पृथग् ज्योतिष्टोम और यत्किमपि तत्र सकाम कर्म मीमांसादि रीत्या यज्ञादिषु प्रवृत्तः मा भूत्। किंच परोक्षाणां भूयसामर्थानां सद्भावोपोह सूचितः। अपि यह सूचितः, अपोह नहीं, अपि यह तत्र अशुद्धं मुद्रितं। भूयसामर्थानां परोक्षाणामपि सद्भावः यह सूचितः, किन्तु मुख्याविरोधेन इति न विस्मर्तव्यम्। अभिमत सकल प्रयोजनम यह सिद्धयः। का सिद्धयः? अभिमत सकल इत्यनेन धर्मार्थ काम विषयकानां सर्वविधानां प्रयोजनानां सिद्धि। मंत्रदेवतानां स्वबुद्धौ समवभासः। मंत्रदेवतानां स्वबुद्धौ समवभासः। तत्र मंत्रदेवतानां मंत्राणाम् अधिष्ठात्रीणां देवतानां स्वाध्यायादिष्टदेवता संप्रयोगः इति पातञ्जलः। मंत्राम्रेणनेन मंत्रस्य प्रतिपाद्य देवतायाः बुद्धौ अवरोहः भवति। बुद्धौ तत्र तस्य अवभासः भवति। समुचितपदवाक्यादिस्फुरणम् इत्येवमादीनां फलवद् आरम्भ अनवयिनां सद्भावात् सकललक्षणम्। अभिमत सकल प्रयोजन सिद्धया इत्यस्मिन्
सकलप्रयोजनम् इति पदेन किं निर्दिष्टं? मन्त्रादीनां ग्रन्थारम्भसमये युक्तं समहितं तदप्रतिपत्तौ शिष्याणाम् इह प्रवृत्तियोगात्। तो सर्वो जनाः प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते, अय आह्वणकं वर्तते। प्रयोजनम् अनुद्दिश्य न मन्दोऽपि प्रवर्तते। तो विदुषां तत्र प्रवृत्तिः कथं स्यात् प्रयोजनाभावात्? अत एव तत्र सम्बन्धविधेय प्रयोजनाधिकारी तत्र व्युत्क्रमेण सर्वे सर्वेपि अनुबन्धाः अत्र व्याख्याता भगवता पदपादाचार्येण। तदप्रतिपत्तौ शिष्याणां यः प्रवृत्तियोगादिभावः। इदानीं शारदा पठ्यतां बहुभिः। जी शारदा। शारदा शारदा भवति काश्मीर मंडले प्रसिद्धे यं देवता तत्र निवृत्ता आचार्येण अयं ग्रन्थः कृत इति तदनुस्मरणोपपत्तिः सकलागम नावादिदेवतेयम् इति वा इति स्मातं यदनुग्रह्य यमारम्भम् आरम्भतेषां शिष्याणां कालपरम्परया अवस्थितानां ग्रहणम् एतत्ते तथा परिशुद्धम् इति वक्ष्यमाणमन्त्रदेवता प्रतिपत्त्याद् उत्पत्ति चितामिति भावः। वितरणं दानं यद्यपि शारदाया वित्तयोन्यादि पुनयो वित्तया अनुस्मरणम् इह क्रियते तथापि संभाविता संयुक्तोत्तरतया तेषाम् अन्वयो न विरुध्यत इति विशेषणानि योज्यन्ते तत्र वर्तन् सामान्यजनकार वाकाब्दिभिप्रायेण शयिकाम् आह चित्तादिसंघातव्ये अतिरिक्ताया इति चित्तादीनां संघाता शरीरम् एव तच्च शारदाया पादकस्येवाधीयते चित्तशुद्धिं हि चित्तादिसंघातातिरिक्तैव विभीतं शारदा पदस्य बहुविधा व्युत्पत्तयः सन्ति। शार नाम ज्ञानं, शारं ददाति इति शारदा। शरद् इति शरद् भवति ऋतुः, ऋतुविशेषः। शरदर्तौ शरदनवरात्रौ आराध्यत्वात् शारदा। शारद नाम यत् सदैव शरद ऋतुः भवति, शैत्यं भवति, तत् काश्मीरस्य काश्मीरमण्डलस्य अधिष्ठात्री देवी शारदा। काश्मीरमण्डले प्रसिद्धेयं देवता, तत्र निवसता आचार्येण अयं ग्रन्थः कृतः इति तदनुस्मरणोपपत्तिः सकलागमानाम् अधिदेवतेयम् इति वा युष्माकं किं मङ्गलाचरणे वर्तते। शारदा वितरतु परिशुद्धिं चेतसः शारदावः। तो परिशुद्धिम् अत्र एकास्यास्य कृतेपि कश्चित् इतिहासः वर्तते। भगवान् शङ्कराचार्यः काश्यां स्थितः, ब्रह्मसूत्रभाष्यं निर्माय तत्र गङ्गायाः तटे स्थिताः। तत्र एका बालिकारूपेण भगवता शङ्करभगवत्पादेन राजराजेश्वरी अम्बिकायाः राजेश्वरी भगवत्याः दर्शनानि विहितानि। तया निर्दिष्टः जे भवता ब्रह्मतत्त्वं सम्यक् कृत्वा ज्ञातं, भवता पुरुषतत्त्वस्य उपनिषद्ब्रह्मणः सम्यक् व्याख्या विहिता, किन्तु विमर्शतत्त्वं प्रकृतितत्त्वं शक्तितत्त्वं भवता नैवाधिगतम्। अत एव तज्ज्ञानाय भवता काश्मीरेषु गम्यते। काश्मीरमण्डले तत्र स्थित्वा भवान् मदनुग्रहेण सर्वेषामेव किं तत्र आसीत् सर्वज्ञपीठम् आरक्ष्यति। चतुर्दिक्षु समागतान् पण्डितान् शास्त्रार्थी परितोष्य सर्वज्ञपीठम् आरक्ष्यति इति भगवत्या निर्दिष्टः भगवान् भाष्यकारः शारदा पीठम् आगतः। अत एव तत्र निवसता आचार्येण तत्र भगवान् कञ्चित् कालं यावत् शारदा देशे अर्थात् काश्मीरमण्डले स्थितः। अयं ग्रन्थः कृतः। तो अस्य ग्रन्थस्य प्रपञ्चसारग्रन्थस्य निर्माणं क्वाभूत् तत्र अभूत् किं काश्मीरेषु। तदनुस्मरणोपपत्ति तत्र वस्तुगत्या अर्थगत्या वस्तुगत्या इदानीमपि बहवः साधकाः काश्मीरेषु निवसन्ति। पुरस्थकाश्मीर नाम कश्चित् तीर्थस्थानं शक्तिपीठं वर्तते। तस्मिन् पीठे स्थित्वा श्रीविद्यामन्त्राणां यद्वा एतेषां मन्त्राणां
ये अस्मिन् प्रपञ्चसारे उल्लिखितानां मन्त्राणां तद् झटिति सिद्धिर्भवति इति कृत्वा ते तत्र इदानीमपि निवसन्ति। प्रायशः दाक्षिणात्याः सन्ति, किन्तु तत्र सिद्धिलाभेन सिद्धि आसन्नसिद्धि इति लोभेन ते सर्वे तत्र इदानीमपि स्थित्वा पुरुषणादिकं कुर्वन्ति। इति वः युष्माकं यदनुग्रहाय अयम् आरम्भः तेषां शिष्याणां कालपरम्परया अवस्थितानां ग्रहणं चेतसः परिशुद्धिं। ये भगवतः शङ्कराचार्यवर्याणां नवशिष्याः एकः स्वयं दीक्षिताः, येषां दीक्षानां प्रतिग्रन्थे भिन्नं वर्तते। क्वचित् स्वतन्त्रानन्दनाथः, क्वचित् सिद्धस्वतन्त्रानन्दनाथः इति दीक्षानां वर्तते। येषां योग अर्थात शक्तियोग शिवयोग परंपरायां दीक्षितानाम् इदानीन्तनानाम् अपि अनुग्रहाय येषां कालपरंपरया अवस्थितानां साम्प्रतिकानाम् इदानीमपि ये शिष्यप्रशिष्य परंपराया वर्तमानाः तेषां अनुग्रहाय अयं ग्रन्थः प्रणीतः। यद्यपि शारदायाः विश्वयोन्यादियोगितया अनुस्मरणं यो क्रियते, तथापि संभाविता शङ्कोत्तरतया तेषाम् अन्वयो न विरुध्यत इति तथा विशेषणानि योज्यन्ते। तत्र प्रथमं सामान्य जन चार्वाकादि अभिप्रायेणाशङ्कमाः चित्तादिसङ्घातव्यतिरिक्तायाः। तो चित्तादिसङ्घात चित्तम् आरभ्य शरीरं प्राणम् इन्द्रियम् अन्तःकरणचतुष्टयम् इत्यादिषु येषाम् आत्मबुद्धिरभवति ते अत्र एकेनैव सामान्यजन इति पदेन निर्दिष्टाः। सकलजगदधीशा सकलजगदधीशा विश्वस्य तत्र सकलजन सामान्यजन चार्वाकादि अभिप्रायेण आशङ्कामाः चित्तादि संघात व्यतिरिक्तायाः चित्तादीनां संघातः शरीरमेव। स्थूलमपि शरीरं शरीरमेव, सूक्ष्मशरीरमपि शरीरमेव, कारणशरीरमपि शरीरमेव। तच्च शारदायाः साधकस्यैव वा गृह्यते। चित्तशुद्धिं हि चित्तादि संघातातिरिक्तस्यैव साधयितुम् अर्हति इति भावः। चित्त व्यतिरिक्तं यस्य शोधनं भवति, तो ये किं नहि किं भवति प्रक्षालनाधिपङ्कस्य दूरादस्पर्णै पङ्कात् पङ्केन पङ्कस्य क्षालनं न भवति। एवं देहाभिमान प्रहाणम् एव भवति देहस्य शुद्धिः। सूक्ष्मशरीराभिमानित्व प्रहाणम् एव भवति सूक्ष्मशरीरस्य। कारणशरीरस्य स्थूल सूक्ष्म शरीरयोः कारणत्वं कारणशरीराभिमानित्वम् एव अभिमानित्वम् अत्येतुं भवति कारणशरीरस्य शुद्धिः। तो यह स्वयं स्थूलेन स्थूलशरीरं सूक्ष्मशरीरम् इत्यादीनां शुद्धिः न भवितुमर्हति। अत एव शारदायाः साधकस्यैव अत्र गृह्यते। तो तत् केवलं शारदाम्बिकायाः एव उपासनया शुद्धिः नाम भवितुं शक्नोति, अन्यथा नहि। चित्तादिसङ्घात अतिरिक्त एव साधयितुम् अर्हति इति भावः। यः चित्तशुद्धिः यः अंतःकरण स्वतः अंतःकरणसम्भिन्नः तेनैव चित्तशोधनं विधातुं शक्यते। चित्तशोधनं चित्तेनैव न भवितुं न शक्नोति। श्रीमद्भागवते रामचन्द्रमहाभागा एक कथा आयाति हंसोपाख्याने। तत्र सनन्दनादयः हंसरूपिणं भगवन्तं पृच्छन्ति, यद् चित्ते विषयाणि सन्ति, विषये चित्तं सम्पृक्तं, तो उभयोः एवं अन्योन्य किं सन्ति, अन्योन्य संपर्के सति चित्तशुद्धिः कथं सम्पाद्यते। चित्तस्य शुद्धिं हि चित्तादिसङ्घातातिरिक्तेव साधयितुम् अर्हति इति भावः। तदेव कुत इति। अतएव प्रायशः चित्तशुद्ध्यर्थम् अपि ये गुरूणां शरणागतिरेव तावत् अपेक्षते। सत्त्वे तावत् सिद्ध एव तस्याः चित्तशुद्धिवितरणसामर्थ्यं निरूपणीयम् इति भावः। विश्वकार्यकारणत्वेन विश्वशब्देन इदं कृष्णं जगद् गृह्यते, तत् कार्यं सन्निवेशादि योगात्।
कार्यं च कारणपूर्वकं प्रसिद्धविश्वं तत्र व्युत्पत्त्या विश्वं नाम सृष्ट्वा तत्र व्यापनार्थ धातुः वर्तते तत् सृष्ट्वा विश्वं यत् सृष्ट्वा यस्मिन् व्याप्यते तत् सृष्ट्वा तदेवानुप्राविशत् इति रीत्या विश्वम् इति पदं निष्पाद्यते तो कृष्णं जगत् यत्किमपि भगवता भगवान् यत्किमपि निर्माय यस्मिन् अन्तर्यामितया व्याप्तः तत्सर्वं भवति विश्वं तद् कार्यं सन्निवेशादियोगात् कार्यञ्च कारणपूर्वकं प्रसिद्धम् इति भावः यह व्यङ्ग्यभिप्रायेण शङ्का शङ्का समष्ट्यभिप्रायेण परिहारः तो व्यङ्ग्यभिप्रायेण तत्र यदि एकायाः शङ्कायाः समाधाने सति समेषामेव शङ्कानां परिहारः क्रियते तेन तयोरभेदो अपि इह उपदिष्टो भवति वेदः विश्वकर्तुः विश्वेन वेदः अपि भङ्ग्या सूच्यते अपूर्वपरिणामत्वाभ्युपगमात् अत्र परिणामः अत्र दधि दुग्धादीनां दधिरूपेण यद्वा सुवर्णस्य काटक हाटक कटक रुचिरादिरूपेण परिणामः अत्र नास्ति अपूर्वपरिणामत्वाभ्युपगमात् सकलकायिकादि कर्मणाम् अनुष्ठितानां यदुत्तरकालं स्थायि रूपं तद् अपूर्वम् अपूर्वपरिणामः यत् अधिष्ठादिजनकत्वेन यत् अदृष्टादिजनकत्वेन अपूर्वादिजनकत्वेन यद् उत्तरकालस्थायिरूपत्वं तद्भवति अपूर्वं तु तत्र अपूर्वपरिणामत्वं यतो हि शास्त्रादिभ्यः अभ्युपगम्यते अत एव तत्र अभेदः अपि उपदिश्यते नो चेत् अकृतभ्यागम और कृतप्रहाणं स्यात् केनचित् कर्मणः फलं येन नैव कृतं स भोक्ष्यति येन कृतं तस्य फलम् एव न भविष्यति तो एवं तद्व्यावर्तनाय अपूर्वपरिणामत्वम् अभ्युपगम्यते कर्मापूर्वस्यैव परिणाम एतद् विश्वमिति जैमिनीयानाम् अभ्युपगमः परिणाम एतद्विश्वम् इति जैमिनीयानाम् अभ्युपगमः कर्मापूर्वस्य कर्मणां यत् अपूर्वं कर्मभिः यत् अपूर्वं जन्यते तस्य तस्य एव परिणामः परिणामभूतः विश्वं यत् समष्टि प्रारब्धम् आदाय जीवानां विश्वं निर्मीयते तो ये जैमिनीय एकदेशानाम् अभ्युपगमः प्रायशस्तु तत्र न कदाचित् अनीदृशं जगत् एवम् एव भवति शर्मा जी आचार्य तत्तु अस्त्येव शाश्वतत्वेपि कर्म कारणता तु सर्वतस्य अङ्गीक्रियतामेव नाम शाश्वतं स्यात् जगत् किन्तु गमनागमनादिकं तु न केनापि व्याहन्यते अतः कर्मणां कारणता शाश्वती एव तत्रापि अतः कर्मेति मीमांसकाः नहीं अत्र कर्मणोऽपीति अपूर्वद्वारेण इति भावः तत्र किं सृष्टेः पूर्वं कृतानां कर्मणाम् अपूर्वत्वेन भावी सृष्टिः जन्यते यद्वा सृष्टिः सदैव ईदृशी एव वर्तते केवलं जीवानां कर्मणाम् एव अपूर्वपरिणामः भवति जीवानां कर्मणामेव तत्र पूर्वकृतानाम् अपूर्वत्वेन स्थितानां तत्र उत्तरकाले सृष्टिरूपेण परिणतता भवति किन्तु सृष्टेः स्वरूपं शाश्वतम् ईदृगमेव तत्र उत्पादविनाशो न स्वीकार्य इति तेषां मतम् अनुमानम् इति तदेतदुपनस्य तदनुमानं तदिति भावः कार्यत्वेन अनित्यत्वाद् इति कर्मापूर्वस्य अनित्यत्वाद उपादानानन्तरं उपादानान्तर सापेक्षत्वमेव अतो न तन्मूलकारणं स्यात् इति भावः तत्र कर्म अपूर्वस्य अनित्यत्वाद उपादानान्तरं उपादान अनन्तर सापेक्षत्वमेव तत्र अनुमानेन तत् यदेतदुपन्यस्तं अनुमानं तद् इति भावः कार्यत्वेन अनित्यत्वात् यथा कर्मणां तत् यथेह कर्मचितो लोकः क्षीयते तथैव अमुत्र तद् यथेह कर्मचितो लोकः क्षीयते तत्र अदृष्टं पूर्वं वा जनयेत् न वा जनयेत् कर्मणां यत् क्षयिष्णुत्वात् कर्म अपूर्वादिकं जनित्वापि तस्य फलस्यापि भङ्ग्या क्षयिष्णुत्वं भवत्येव अतो न तन्मूलकारणं स्यादिति भावः मूलग्रहणेन कर्मापूर्वस्यैव सहकारी कारणत्वम् अभ्युपगतम्
वक्षति सृष्टिहेतुकर्मोन्मुख्यानन्तर्यार्थो अयम् अथ शब्दः। अतः सृष्टिहेतुकर्मोन्मुख्या आनन्तर्यार्थो अयम् अथ शब्दः। सर्वमक्षिण्य यथ शब्दः कुतस्मात् गृहीतम्? अथा भवन् ब्रह्म श्रीहरीश्वराख्या पुरा प्रधानात् प्रलयावसाने गुणप्रभिन्न जगतोस्य सृष्टिस्थितिक्षयस्पष्टविनिविष्टचेताः स्पष्टनिविष्टचेताः। तो अथ पुरा प्रलयावसाने प्रधानात् तस्य जगतः सृष्टिस्थितिक्षयस्पष्टविनिविष्टचेताः गुणप्रभिन्न ब्रह्महरीश्वराख्याः अभवन्। तो अत्र मीमांसकमतं मन्ये एभ्यः न अधृतम्। तत्र एकांशेन स्थितो जगत् इत्युक्त्वा तत्र सार्वकालिकं ब्रह्माण्डीयं विनाशः न स्वीक्रियते, किन्तु ब्रह्माण्डानाम् अनन्त्यात् एकैकशः ब्रह्माण्डोत्पत्तौ तत्र कारणता एतादृशी स्वीकर्तुं शक्यते। सृष्टिहेतु कर्मोन्मुख्य आनन्तर्यार्थो अयमथ शब्दः। अस्य ग्रन्थस्य द्वितीयः अथा भवन् ब्रह्महरीश्वराख्या विषयादिमन्वानाः मत्वात् ग्रन्थस्यारम्भणीयत्वे सिद्धे अयमुत्तरश्लोकावतारः। एतावता ग्रन्थस्य आरम्भः यत् भवति, ग्रन्थस्य अनुबन्धः, ग्रन्थस्य अनुबन्धे आरम्भः तु ग्रन्थारम्भः अनुबन्धयोः अनुबन्धः अनुबन्धचतुष्टये ग्रन्थारम्भहेतुः अपि सम्मिलितः। चतुर्णाम् आहत्य अनुबन्ध इति नाम भवति। सम्बन्धविधे प्रयोजन, सम्बन्धविधे प्रयोजन और फलम् अधिकारी संबंध विषय प्रयोजनानि अनुबन्ध। अधिकारी संबंध विषय प्रयोजनानि अनुबन्ध। तत्र विषयमात्रम् अत्र प्रोक्तं। साक्ष्यस्येव अनित्यत्वं युक्त अथ शब्दः सृष्टिहेतुकर्मोन्मुख्या अनन्तार्यर्थो अयं शब्दः इति सर्वसाक्षिणा इति नित्यत्वे हेतुरुक्तः। साक्ष्यस्येव यनित्यत्वं युक्तं न तु साक्षी चिद्रूपस्य इति भावः। साक्ष्यम् अनित्यं तद् जगदादिकम् और साक्षी इत्यस्य चिद्रूपत्वं। साक्षित्वेपि उपादानत्वं विश्यत इति। साक्षित्वेपि उपादानत्वं विश्यते एव वक्ष्यति च शारदैव तद्वारेण जगदुपादानं निमित्तं चेति। तत्र स्फुरत्तावादः, स्फुरत्तावादे संवित शक्तिः स्फुरणम् एव भवति जगत उपादानं। तत्र अभिन्न निमित्तोपादान कारणम् अपि अत्र न स्वीकृतम्। अन्तानन्तस्फुरत्ता जयति जगति सा शाङ्करी स्पन्दशक्तिरेव अत्र उपादानं निमित्तं च अभिन्नं च। राद्धान्तः सिद्धान्तः प्रधानादेरिति परमाणुवादिग्रहणं सांख्याभिप्रायेण आशंका सांख्या बार्हस्पत्यादि अभिप्रायेण। बार्हस्पत्ये चार्वाकेकदेशिनः बार्हस्पत्या भवन्ति। लोकायतिका चार्वाका बार्हस्पत्या इति एतेषां साहचर्यं विद्यते। परिहारः सांख्याभिप्रायेण आशंका चेतना अनधिष्ठितस्य अनधिष्ठितस्य इति प्रधानादैरपि कथञ्चित् कारणत्वम् अभ्युपगतं वक्षति प्रकृतिपुरुषकाला द्विविधा इत्यादि। तो प्रधानादैरपि कथञ्चित् सांख्य बार्हस्पत्यादि अभिप्रायेण सांख्याभिप्रायेण आशंका परमाणुवादिकं प्रधानादैरिति परमाणुवादिग्रहणं। तत्र परमाणुवादिभ्यो जगदुत्पत्ति परमाणु इति पक्षः काणादानां भवति, वैशेषिकानाम्। एवमाचार्य।
अत्र प्रमादवशात् तत्र आदि सांख्या अभिप्रायेण आशंका सांख्यबार्हस्पत्यादिवारेण प्रधानादेरिति परमाणुवादिग्रहणम् आदिपदेन ओहयोः सांख्य योग वैशेषिक अनन्तरं सांख्य तत्र साङ्ख्यानाम् आदिपदेन तत्र वैशेषिकाणां वक्षति हि प्रकृति पुरुषकाला द्विविधा इत्यादि सर्वाधिष्ठानम् अर्थ इति अर्थ इति पुमर्थं विवृण्मन् दर्शयति सकलं कारणम् इति अमुम् अर्थं विवृण्मन् सर्वाधिष्ठानं सर्वाधिष्ठान समर्थ इति अमुम् अर्थं विवृण्मन् दर्शयति सकलं कारणं न हि इह प्रचितोऽर्थः उपेक्षणीयः सकलस्य जगतो अधीश इति परमार्थसत्त्वस्य अधीशः सत्त्वम् अस्तित्वं तच्च द्विविधं परमार्थसिद्धं प्रतीतिसिद्धं चेति निमित्तमात्रत्वम् एव इति न तु उपादानत्वम् अपि इति भावः अच्छा निमित्तमात्रं न तु उपादानत्वम् इति भावः निरीश्वरसाङ्ख्यादिपक्षेषु तु न कर्मणो अतिरिक्तं निमित्तकारणम् अस्ति सैश्वरसाङ्ख्यादिपक्षम् इति पाशुपदादिग्रहणम् सैश्वरसाङ्ख्याः भवन्ति पाशुपदादयः सर्ववर्ण तदर्थ ये सांख्य सौहार्दम् एतेषाम् अपि प्रसिद्धं शैवागमिकानां सर्ववर्ण तदर्थ समष्ट्यात्मकस्य परमसमष्टिर्विवक्ष्यते अध्यस्तत्वेन अध्यस्तत्वेन इति अध्यास आरोपः अध्यस्तत्वेन इति अध्यास आरोपः तद्वारेण इति अध्यासद्वारेण तस्मिन् सति तथा प्रतीत्युपत्तेरिति भावः तत् द्विप्रकारः परमार्थसृष्टिः इत्यस्य तु न कापि विवादः और प्रतीतिसिद्धि या भवति तस्य अस्तित्वं प्रतीतिसिद्धं परमार्थ प्रतीतिसिद्धि अस्तित्वं भवति आरोपिताकारः तद्वारेण तस्मिन् सति तथा प्रतीति उपपत्तेरिति भावः तत्शेषत्वम् इति तदीयकार्यैकनिष्ठत्वं विग्रहग्रहणं तु एतत् प्रतिपादनार्थम् एव इति भावः इदानीं विरचितपदं विवृणोति शरीर ये प्रतीतिसिद्धिः और अन्यत् परमार्थसिद्धं द्विप्रकारा प्रतीति द्विविधं भवति सत्वम् अस्तित्वं द्विप्रकारं प्रतीतिसिद्धं तत्प्रसिद्धं और न परमार्थसिद्धं प्रसिद्धं प्रतीतिसिद्धि परमार्थसिद्ध इति अन्ये केचन वेदान्तिकदेशिनः ईश्वरसृष्टि इति नाम्ना जानन्ति प्रतीतिसिद्धं यत् केवलं प्रतीतिमात्रं भवति तस्मिन् तत्र अध्यारोपः अध्यस्तत्वेन अध्यारोपः तत्शेष अन्यस्मिन् अन्यधर्मत्वारोपः भवति अध्यारोपः तदीयकार्यैकनिष्ठत्वं विग्रहग्रहणं तु एतत् प्रतिपादनार्थम् एव इति भावः विरचितपदं विवृणोति शरीरवत्वेन मूर्त्याभासेन मूर्त्याभासेन दुग्धावधौ झषसमाकुले तो वक्तारम् अजमव्यक्तं रूपं मायिनं विभो स्वनिष्पत्तिं च कृत्यञ्चे विचिन्त्य समाविदन् त्रिदेवता ब्रह्म विष्णुरुद्रादयः शिष्टपदानि तु स्थूलविषयकथनेन एव व्याख्येयानि स्वातन्त्र्येण हेतुम् यस्य स्थूलविषयकथनं शिष्टपदानि यत् तत्र यत् रूपकं वर्तते तत्र अस्य रूपकादिव्याजेन यत्र देवाः यत्र भगवन्तः तत्र क्षीरसागरस्य तटे गच्छन्ति तत्र क्षीरसागरः किम् इति शुद्धं चित्तम् एव क्षीरसागरं गन्धारम्भे अस्माभिरधीतम् सकल जगतो जगति जगतोरधीशनेन स्वभावता गम्यत इति भावः स्वातन्त्र्येण हेतुः तर्हि
अधिष्ठातृत्वेन इति सकलजगतोरधीशनं हि तयोर्यथेष्टविनियोगं प्रति पर्याप्तत्वं तदेव च अधिष्ठातृत्वम् अतः प्रवर्तकत्वाद् विकारित्वं स्यादिति भावः। शाश्वती इति नित्या सन्निधि मात्रेणैव प्रवर्तकत्वेन अविकारित्वादिति भावः। तर्हि इति प्रधानप्रवृत्तौ तदप्रवृत्तौ च निर्विशेष अनवस्थत्वम् एकरूपत्वम्। प्रधानप्रवृत्तिः और प्रवृत्ति स्यात् न वा प्रवृत्तेः अभावेपि निर्विशेष अवस्थत्वं भवति एकरूपत्वम्। परमार्थस्तदभावे अपि इति तत्र किं भवति एकरूपत्वं यथा देवदत्तगृहं काक ध्वांशवान् कस्य देवदत्तगृहम् इत्यादिवत् परमार्थस्तदभावे वस्तव वास्तव समीक्षायाम् इत्यर्थः मायाद्वारेण मायेव तावत् चिदवस्तुनि स्वाम् अवभासयति स्वस्मिन् स्वात्मस्वभित्तौ कलयति धरणीम् आशिवान्तं जगत्या सा स्फुरत्ता शक्तिः स्पन्दशक्तिः सा एव माया इति पदेन अत्र अद्वैतपरम्परायां सा एव माया तावत् चिदवस्तुनि स्वाम् अवभासयति ततश्च स्वाधिष्ठानस्य स्वतन्त्रस्य तस्य चिद्वस्तुनः कारणत्वम् अपि अवभासयति। यदि स्वयं अधिष्ठानभूतस्य पृथक्चैतन्यस्य स्वतन्त्रस्य चिद्वस्तुनः कारणत्वम् अर्थात् अधिष्ठातृत्वम् अत्र कारणत्वं कार्यकारणभावः अत्र नास्ति तो तस्य कारणत्वम् अपि मायया एव अवभासयति। ततस्तस्मात् बुद्ध्यादि अर्थजातम् अपि इति भावः। तत्र मायायाम् अन्तर्पतितः तत्र सामान्यचैतन्यत्वेन कारणत्वं मायया अवभास्यते बुद्ध्यादि विशेषार्थं तत्र विशेषचैतन्यरूपेण बुद्ध्यादि अर्थजातम् अपि अवभास्यते इति भावः। पक्षान्तरेषु इति क्रमोपन्यस्तचार्वाकजैमिनीयाद्य विभगमे एवं विध कारणत्वस्य अपि प्रातीते क्रमोपन्नस्य चार्वाकजैमिनीयाद्य विभगमे तत्र कश्चित् अर्थक्रमः बलीयान् भवति इति अर्थरीत्या चार्वाकम् आरभ्य जैन चार्वाक बौद्ध इत्यादि आरभ्य और सांख्य योग न्याय वैशेषिक और मीमांसा पूर्व मीमांसा अत्र एवं ज्ञातव्यम् यथा मीमांसायाः ब्रह्मकाण्डस्य वेदान्तानां ब्रह्मकाण्डस्य शेषित्वं भवति आगमानां यथा स्मृतीनां शेषित्वं कर्मकाण्डस्य भवति एवमेव आगमानां शेषित्वं भवति ब्रह्मकाण्डस्य ये भास्करराय मते। अत्र क्रमोपन्यस्तचार्वाकजैमिनीयाद्यभिगमे एवं विध कारणत्वस्य अपि पक्षान्तरस्य बुद्ध्यार्थ तत्र कारणत्वं तत्र केवलं तस्य आभासमात्रं प्रातीतिकस्यापि इति भावः। द्विधा पारमार्थिकम् अद्वितीयम् आसीत् पारमार्थिकम् अद्वितीयम् आसीत् प्रतीतिसिद्धि तो प्रतीतिसिद्धानां विषयेपि एवमेव ऊहा भवति। पारमार्थिककारणत्वस्यापि अन्तानुपपत्तिः अपि शब्देन उक्तं सा च अनुपपत्तिः अत्र तत्रैव उक्ता एव। पारमार्थिककारणत्वस्य अत्यन्तानुपपत्ति तत् पारमार्थिककारणं सुवर्णादिभ्यः कटकरुचिक हाटककुण्डलादीनां यथा परिणामः भवति तदैव भगवान् एव तत्र जगदादिकारेण स्वात्मानं परिणामयति यद्वा स्वतः परिणमति इत्यादीनामपि अत्र निरासः वर्तते। सा च अनुपपत्तिः तत्रैव उक्ता इत्यपि अनुपपन्नं चित्तशुद्धिवितरणसामर्थ्यं च इति तस्याः द्विमात्रविग्रहत्वात् तस्य चित्तस्य सकलगतिः इत्यादि योगाच्च इति भावः। चित्तशुद्धिवितरणसामर्थ्यम् अपि चित्तादि अतीतस्य एव भवति इति उपरि अवोचामः। इह शारदायाः स्वरूपतः स्थूलपर्यन्तं तत्त्वस्वरूपपर्यन्तं च अवरोहम् च विदधत एतदपि सूचितम्। शारदायाः स्वरूपतः स्थूलपर्यन्तं तत् तत्त्वस्वरूपपर्यन्तं स्थूलपर्यन्तं तत्र स्थूलवैखर्यादि
रूपपर्यन्तं तत्त्वरूपपर्यन्तम् अकारादिक्षकारान्त वाच्य यद्वा ककारादिक्षकारान्त वाच्य षट्त्रिंशत् तत्त्वात्मकं यद्वा शाब्दीषष्टि रूपपर्यन्तं च आरोहं च विदधत तत्र शारदा स्वरूपं स्थूलस्वरूपात् सूक्ष्मस्वरूपपर्यन्तं सूक्ष्मस्वरूपम् आसाद्य स्थूल शरीरपर्यन्तं स्थूलरूपपर्यन्तं तस्य आरोहावरोह अपि भवति इति भङ्ग्या सूचितं साधकानाम् अनुष्ठानावशेषकान्ति अवशेषकालेषु मन्त्रदेवताया स्वरूपतः स्थूलरूपदर्शनम् मंत्र देवता इत्यादीनां स्थूलरूपदर्शनं ततः स्वरूपपर्यन्तं च आरोहावरोह वृत्त्या अनुसन्धानं कार्यम् इति इदानीं गायत्री मंत्रादि अनुष्ठान यद्वा पुरस्चरणादिकाले तत्र यावत् जपति तावत् मंत्रस्य सूक्ष्मं तारास्तुते तत्र वर्तते मूर्तिस्ते जननी त्रिधाम घटिता स्थूलाति सूक्ष्मापरा स्थूल सूक्ष्म और पर विग्रह भगवत्या भवति तो पर विग्रह भवति वासनात्मकः सूक्ष्म विग्रह भवति मंत्रात्मकः यंत्रात्मकः वा स्थूल विग्रह भवति ध्यानश्लोक पठितम् ध्यानश्लोके या यत् वर्तते तद्भवति स्थूलरूपं तथापि यदानीं विनियोगः देवतायै समर्प्यते मंत्रजपादिकं विधाय तदनन्तरं स्थूलरूपम् अवशिष्यते स्थूलरूपं तदानीमपि भवति पुनः यदानीं ऋषि षडङ्गादिन्यासादिकं कृत्वा ध्यानश्लोकपूर्वकं गुरुमन्त्र देवतात्मनाम् ऐक्यं विभाव्य मन्त्रजपः क्रियते तदानीं सूक्ष्मशरीरं सूक्ष्मरूपं पुनः उपतिष्ठते तो तत्र भवति अवरोहपक्षे स्थूलशरीरं यत् तान्त्रिकैः श्रीविद्याक्रमे यत् विश्रान्तिचक्रम् इति मन्यते तत्र स्थूलशरीरं भवति विश्रान्तिचक्रे मूलाधारे कौलिकानां वाममार्गे दक्षिणमार्गे विश्रान्तिचक्रं भवति सहस्रारे योगिनः आरोहपक्षे सहस्रारपर्यन्तं गत्वा तत्रैव निवसन्ति तत्र शिवयोः सामरस्यं चिरकालं यावत् विभावयन्ति ततः अभ्युत्थाय पुनः अवरोहपक्षे मूलम् आगत्य तत्र स्थूलरूपम् आसादयति दिव्याः स्थूलरूपम् आसाद्यते स्वरूपपर्यन्तं च किञ्च शारदाया ईदृशीं स्थितिं यद् वदन् एतदपि दर्शयति परदेवतायाः तत्तदायतनेषु सन्निहितानि विश्वेश्वरमहालक्ष्म्यादिरूपाणि अपि एवमेव प्रतिपत्तव्यानीति तत्र भगवत्याः तत्तद् आयतनेषु तत्र मूल ब्रह्म विष्णु रुद्र इत्यादि ग्रन्थिषु भगवत्याः विश्वेश्वर महालक्ष्मी इत्यादि तत्तद्देवतानां रूपाणि अपि एवमेव प्रतिपत्तव्यानि अथ विषयादिकं वदन् विषयं तावद् विभजते स्थूलैकी विषयस्तावदभिधीयते स चैवं पञ्चविधः प्रथमार्धेन स्थूलं विषयः अतिटता अकचटतप इत्यमी वर्णाः आद्या येषामिति समासः अकचटतपाद्याः अर्थात् येषां वर्णानाम् अकचटतप इत्यादीनि आदौ भवन्ति ते भवन्ति अकचटतप आद्याः ननु कथं विराड अत्र उक्त इति तत्राह विराट स्थूल तु विराट एव भवति मातृकाक्षरन्यासस्थानम् इति तस्य अवयव कृत्तिरियं विराट इति स इति भावः अवयवकृत्तिः विराट भवति तत्र विराट एव साक्षात् न भवति इति अस्य समाधानं कृतम् अत्र सचेह समष्टिव्यष्टिरूपो अभिप्रेतः अवकृप्तिः किन्तु केषाञ्चित् मते कस्मिंश्चित् क्रमे विराट एव भवति कथं भवति यतोहि अकारादिवर्णानां कतिचित् कोटियोजनविस्तीर्णं मण्डलं भवति अकारस्य 8 कोटियोजनविस्तीर्णम् अक्षलक्ष योजनविस्तीर्णं भवति अकारस्य मण्डलं ततोपि द्विगुणितम् आकारस्य ततोपि द्विगुणं तथैकारस्य इकाराद्विगुणितम् ईकारस्य एवं सर्वेषाम् आहत्य तद्मण्डलं यत् विस्तीर्णं भवति तस्मिन् सम्पूर्णं विश्वं विराडपि समाविष्टं भवति अतैव वर्णाक्षराणां मण्डलम् अत्र यत् प्रोक्तं तत्र नातिव्युत्पन्नानां बुद्धौ अवताराय प्रोक्तम् उभयोः अकारादिवर्णानां यत् विराट रूपं यत् प्रोक्तं तत्र न्यासे यथा पिण्डे तथा ब्रह्माण्डे न्यासादिकं क्रियते तत् न्यासादिकं तस्य अनुरोधेन पिण्डाण्डयोर ऐक्य अनुरोधेन एवम् उक्तम्
अन्यथा तु मतान्तरे तु अकारादिवर्णानाम् एव ब्रह्माण्डव्यापकत्वं भवत्येव। इतः अग्रे श्वाध्येष्यामः। ओम नमो अहम पदार्थाय लोकानां सिद्धिहेतवे सच्चिदानंदरूपाय शिवाय परमात्मने। ओम नमः शिवाय सततं पंचकृत्य विधायिने चिदानंद घन स्वात्म परमार्थावभासिने। नारायण। नारायण। प्रणाम स्वामी जी। नारायण। प्रणम्यन्ते स्वामी जी। नारायण। द्वितीयमहाभागा जी संपदा मातृका इत्यस्मिन् किन् प्रत्ययः भवति? कण्व। कन का अल्पा माता मातृका अल्पार्थे कन प्रत्यय संपदा अल्पान्ते कस्मिन् अज्ञातार्थे अपि कश्चित् प्रत्ययः भवति। अज्ञाता अपि अज्ञातार्थेपि कन प्रत्यय अज्ञाता माता माता इति अज्ञात मातृका अच्छा, धन्यवाद। अथवा ह्रस्व ह्रस्व ले प्रणाम होगा इतना तो प्रणाम सबको प्रणाम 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 सब।